वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। ఓం నమో పద్మావత్యై నమో నమః. శుభోదయం. శుభాన్ని కలిగించేటువంటి శ్రీ క్రోధినామ సంవత్సరం, ఉత్తరాయణం, శిశిర ఋతువు, మాఘమాసం, శుక్లపక్షంతో కూడినటువంటి చతుర్దశి తిథి పూర్వకంగా సాగుతూ ఉన్నటువంటి చక్కని జయవారం అనబడేటువంటి మంగళవారం నాడు అదిగో సమస్త మంగళాలను శుభాలను వనగూరుస్తూ చిరునవ్వులతో మాతృమూర్తి మంత్రమూర్తి అయినటువంటి శ్రీమతి పద్మావతి దివ్య మాతృమూర్తి చక్కగా తమ యొక్క అనుగ్రహ విశేషాన్ని సమస్త విశ్వానికి కూడా అందిస్తూ తమ నిత్య తిరు కళ్యాణ విశేషాన్ని నిర్వహించుకుంటూ ఉన్నటువంటి శుభంకరమైనటువంటి క్షణాలు. ఈశానాం జగతోస్య వెంకటపతేః విష్ణోః పరాం ప్రేయసీం తద్వక్షస్థలనిత్యవాసరసికాం తత్క్షాంతి సంవర్ధినీం పద్మాలంకృతపాణిపల్లవయుగాం పద్మాసనస్థాం శ్రియం వాత్సల్యాదిగుణోజ్వలాం భగవతీం వందే జగన్మాతరం. అమ్మా జగన్మాత, మీకు నమస్సుమాంజలులు. అద్భుతమైనటువంటి ప్రేమ విశేషంతో శ్రేష్టమైనటువంటి ఆ భగవాను హృదయంలో ప్రకాశించే మీకు నమస్సుమాంజలు అంటుండగా అదిగో అమ్మవారు తిరుకళ్యాణం స్వీకరిస్తున్నారు. గోవింద. ప్రాణేనే శిరోమయో భూః యా వా పృథివీ ప్రకసాపయోభిః గోదావరీ యజ్ఞే మా పునీతాః జగద్భిః సవితృభిః పరిశిష్టైర్దేవమన్వభిః అగ్నేచక్షైః పునాహిమా తేన దేవా అపునతా తేనాపో దివ్యంగసః తేన దివ్యేన బ్రహ్మణా ఇదం బ్రహ్మ పునీమహే పావమానిరధ్యేతి సంభృతకం రసాం సర్వకం సపోతమస్నాతి ఇదం మాతరిస్వనా పావమానిర్య అధ్యేతి సంభృతకం రసాం తస్మై సరస్వతీ దుహే పావమానే స్వస్యయని హిపకస్వతి సంభర్దో రసః బ్రాహ్మణేష్వప్రతగుహిత పావమానేర్దిశంతు నః మాన్ సమర్థయంతు నః దేవైః సమాభృతాః పావమానే స్వస్యయని ఘృతశ్చుతః సంభర్దో రసః బ్రాహ్మణేష్వప్రతగుహిత తేన దేవా పవిత్రేణ ఆత్మానం పునదే సదా తేన సహస్రధారేణ ప్రజాపత్యం పవిత్రం హిరణ్మయం తేన బ్రహ్మవిదో వయం
वयम् भूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सहमा पुनातो सोमस्वस्त्या वरुणः समीच्या नमो राजा प्रमृणाभिः पुनातु माम् जातवेदामोर्जयन्त्या पुनातो भूर्भुवस्सुवः तत्संयोरावृणीमहे दातुं यज्ञाय दातुं यज्ञपतके दैवी स्वस्तिरस्तु नः तन्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् तन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 अपुनदाते एवा भवन् यः एवं विद्वान् यज्ञाय पुनीते भवति एवा बहिः भवयित्वा अन्तः प्रेति पादयति मनुष्यलोक इति मनुष्यलोके एवा येनम् पवयित्वा भूतं देवलोकमिति देवलोकं प्रेति नयति अधीक्षितः एकया आहुत्येत्याहुत्याः इति आहुस्रुवेण सह जुहोति दीक्षितत्वायेति दीक्षितत्वाय सुजा पञ्चमी पञ्चाक्षरेति पञ्चाक्षराः पङ्क्तिः वाङ्क्तः यज्ञम् एवावेति रुन्धे आगोत्यागोत्यैः प्रयुजयति प्रायुजे अग्नये स्वाहा इति आह आगोत्येत्यागोत्याः हि पुरुषः यज्ञमभिः प्रयुङ्क्त इति प्रान्ते तेजा इति मेधायै मनसे अग्नये स्वाहा इति आह मेधया हि मनसा पुरुषः यज्ञम् अभिगच्छति सरस्वत्यै पूष्णे अग्नये स्वाहा इति आह वाग् वै सरस्वती पृथिवी पूषा वाचा एव पृथिव्या यज्ञम् प्रेति युङ्क्ते आपः देवीः बृहतिः विश्वसम्भव इति विश्वसम्भवः इति आहाजाः वै वर्ष्याः ताः आपः देवीः बृहतिः विश्वसम्भव इति विश्वसम्भवः यत् एतत् जुहोना ब्रूयात् दिव्याः आपः अशान्ताः इमं लोकम् येति गच्छेयुः आपः देवीः बृहतिः विश्वसम्भव इति विश्वसम्भवः इति आहास्मै एव येनाः लोकाय देशान्ताः इमं लोकं येति गच्छन्ति द्यावा पृथिवी इति द्यावा पृथिवी इति आहा द्यावा पृथिव्योरिति द्यावा
पृथिव्या हि यज्ञः पुरो अन्तरिक्षम् इति आह अन्तरिक्षे हि यज्ञः बृहस्पतिः नः हविषा धातु इति आह ब्रह्मा वै देवानां बृहस्पतिः ब्रह्मणा एव अस्मै यज्ञम् ब्रूयात् विधेः इति यज्ञस्थानमिति यज्ञस्थानं पृच्छेते वृधातु इति आह यज्ञस्थानमिति यज्ञस्थानम् एव परिति वृणक्ति प्रजापतिरिति प्रजापतिः यज्ञम् अयजता सः अस्मादे सृष्टः पराङ् ऐते सः प्रेति यजोः अवलीनात् प्रेति सा मातां ऋग उदिते अयच्छते यदे ऋग उदयच्छदित्युत अयच्छते तदे औद्ग्रहणस्य औग्रहणत्वमित्योद्ग्रहणत्वं प्रजायोति यज्ञस्य उद्यत्या इत्युतो यच्चैः अनष्टविद्यनोतपे उदिति अयच्छते इति आहो तस्मात् अनुष्टभेत्यनोत्भायोति यज्ञस्य इत्युत यच्चैः द्वादशावात्सबन्धानि दिवात्सबन्धानि उदिति अयच्छन् इति आहो तस्मात् द्वादशभिरिति द्वादशाभिः वात्सबन्धविद इति वात्सबन्धविदः दीक्षयन्ति सा वै एषा अनुष्टगिच्चनोस्तके वागे अनुष्टगिच्चनोस्तके यते यतया दीक्षगति वाचा एवायनं सर्वया दीक्षयति विश्वे देवस्य नेतुः इति आहावित्री एतेन मत्तः वृणीता सख्यम् इति आहाविदेवत्येति पितृ देवत्या एतेन विश्वे राजः युज्यति इति वैश्वदेवीति वैश्वादेवी एतेन जुम्नां प्रणीता पुष्यते इति आह पौष्णी एतेन सा वै एषा सर्वदेवत्येति सर्वदेवत्या आयते एतया ऋचा दीक्षयति सर्वाभिः एवायनं देवताभिः दीक्षयति सप्ताक्षरमिति सप्ताक्षरम् प्रथमं पदम् अष्टाक्षराणि अक्षराणि त्रीणि यानि त्रीणि तानि अष्टौ यद्वेति यन्ति यानि चत्वारि तानि अष्टौ यदे अष्टाक्षरे अक्षराः तेन गायत्री यदे एकादशाक्षरेत्येकादश अक्षराः तेन दृष्टके यदे द्वादशाक्षरे द्वादश अक्षराः तेन जगति सा वै ऋग सर्वाणि छन्दागंसीयते एतया ऋचा दीक्षयति सर्वेभिः एवायेनं छन्दोभिः छन्दाभिः दीक्षयति सप्ताक्षरमिति सप्ताक्षरम् प्रथमं पदं सप्तपदेति सप्तपदाः चत्वरि बसवः चत्वरि बसोरेवावेति एकस्मात् अक्षरात् अनात्तं प्रथमं पदं तस्मात् वाचः अनात्तं तत् मनुष्याः वेति जीवन्ति पूर्णया पूर्णः इव हि प्रजापतिरिति प्रजापतिरिति प्रजापतेः आप्येन्यो नयेतिनि वो नयाः जुहोतिन्यो नादितिनि वो नाद हे प्रजापतिरिति प्रजापतिः प्रजा इति प्रजाः असृजता प्रजानामिति प्रजानाः सृष्ट्यै सामे वै देवेभ्यः यज्ञाय अधिष्ठवाने इति रूपं कृत्वा अवक्रम्येत्यपक्रम्य अधिष्ठतां ते अमन्यन्तायं वै इमे इति उपावत्स्यत इत्युपावत्स्यता सा इदं भविष्यति इति ते इति उपेति अमन्त्रयन्ता ते इति अहोरात्रयोरित्यः महिमानम् अवनिधायेत्यपनिधाय देवान् उपावर्तेतामित्युपावर्तेताम् एषः वै ऋचा वर्णः यते शुक्लम्
कृष्णाजिनस्येति कृष्णाजिनस्य एषा साम्नः यत् कृष्णं सामयोः शिल्पे इति सः इति आहारिक्सामे इत्यकृसामे एव अवेति रुन्धे एषा वै अन्नः यते शुक्लं कृष्णाजिनस्येति कृष्णाजिनस्य एषः रात्र्याः यते कृष्णं यत् एव येन योः तत्रान्यक्तमिति नियक्तं तदे एव अवेति रुन्धे कृष्णाजिनेनेति कृष्णाजिनेन दीक्षयति ब्रह्मणः वै एतते रूपं यदे कृष्णाजिनमिति कृष्णाजिनं ब्रह्मणा एव येन दीक्षयति मां ध्येयं शिक्षमाणस्य देव इति आह यथा यजुरिति यथा एव एतते गर्भः वै एषः यदे दीक्षितः वल्पं वासः प्रेति ओनुटेः तस्मादे गर्भाः प्रावृताः जायन्ते सोमस्य क्रयात् अपेति ओन्मितायते पुरा सोमस्य अपोन्मितेत्यप ओन्मिता गर्भाः प्राजानां परापादुका इति परापादुकाः दुःखीते सोमे अपेति जायते एव तत् अधो इति यथा वशीयागुंसम् प्रत्यपोर्णत इति प्रति अपोर्णते तादृश एव तद् अंगिरसः लोकं यन्तः ऊर्जं वेति अवजन्त ततः यत् अत्यशिष्यतेत्यति अशिष्यता ते सराः भवन् ऊर्क वै सराः यते सरमयीति सरामयी मेखला भवति ऊर्जं एव वेति रुन्धे मध्यतः समिति नक्ष्यति मध्यतः एव अस्मै ऊर्जं दधाति तस्मादे मध्यतः ऊर्जा भुञ्जते ऊर्ध्वं वै पुरुषस्य नाभ्यैमेध्यम् अवाचीनम् अवेद्यं यद् मध्यतः सन्नक्यतीति नक्ष्यति मेध्यं च एव अस्य मेध्यं च व्यावर्तयति दिव्यावर्तयति इन्द्रः वृत्राय वज्रं प्रेति आहरते सा त्रेधा वीति भवते स्याः तृतीयां प्रथः तृतीयां योपः तृतीयां ये अन्तःसरा इत्यन्तः सराः अशीर्यन्त ते सराः अभवन्नेतते सराणां सरत्वमिति सरात्वं वज्रः वै सराः क्षुते खलु वै मनुष्यस्य भ्रातृव्यः यते सरमयीति सरामयी मेखला भवति वज्रेण एव साक्षादिति साक्षात् क्षुधं भ्रातृव्यः मध्यतः अपेति हते त्रिवृदित्रे वर्ते भवति त्रिवृदित्रे वर्ते वै प्राण इति प्राणः त्रिवृतमिति त्रिवृतम् एव प्राणमिति प्राणं मध्यता यजमाने पृथ्वी भवति रज्जूनां व्यावृत्या इति आवृत्यै मेखलया यजमानं दीक्षयति योक्तेन पत्नीं मिथुनत्वायेति मिथुना यज्ञः दक्षिणाम् अभीति अध्यागते तां समिति अभवते तते इन्द्रः अजायते सामन्यताया वै मत इतः अपरः जिरच्यते सः इदं भविष्यति इति तां प्रेति अविशत् तस्याः इन्द्रः एव अचागता सः मन्यता यः वै मत इतः मत यः वै इतः जनिष्यते सः इदं भविष्यति इति तां प्रेति अविशत् तस्याः इन्द्रः एव अजायत सः अमन्यता यः वै मत् इतः अपरः सः इदं भविष्यति इति तस्याः अनुमृष्येत्यनुमृष्य योनिमुह्येति अच्छिदते सा सूतवसेति सूतवसा अभवते तते सूतवसाया इति सूतवसायै जन्म
జై అలమేల్ మంగాంబాయై నమో నమః. ప్రాతస్మరామి రమయా సహ వెంకటేశం మందస్మితం ముఖసరోరుహకాంతిరమ్యం మాణిక్యకాంతివిలసన్ మకుటోర్ధ్వపుండ్రం పద్మాక్షలక్ష్యమణికుండల మండితాంగం. హే ప్రభో గోవింద, ఉదయాన్నే అత్యద్భుతమైనటువంటి కాంతులీనేటువంటి చిరునవ్వులు చెందేటువంటి ముఖంతో ప్రకాశిస్తున్నటువంటి వరోత్తమ మీకు నమస్సుమాంజలు అంటుండగా అదిగో స్వామి వధూవర పూజను స్వీకరించారు. గోవింద. దక్షిణాం సయోనిమితి సాయోనిం ఇంద్రం సయోనిత్వాయేతి కృష్యైత్వా సుదస్యాయా ఇతి సుదస్యాయై ఇతి ఆహా తస్మాత్ అగృష్టవచ్చా ఇత్యగృష్టవచ్చాః ఓషధయః వచ్యంతే సువిప్పలాభ్య ఇతి సువిప్పలాభ్యః త్వా ఓషధీభ్య ఇత్యోషధీభ్యః ఇతి ఆహ తస్మాత్ ఓషధయః ఫలం గృహ్ణन्ति యత్ హస్తేన ఖండోయేత పావనం భావుకా ఇతి పావనం భావుకాః ప్రజా ఇతి ప్రజాః స్యుః యత్ స్మయేత నగ్నం భావుకా ఇతి నగ్నం భావుకాః కృష్ణవిషాణయేతి కృష్ణవిషాణయా ఖండోయతే అభిగృహ్యేత్యభిగృహ్య స్మయతే ప్రజానామితి ప్రజానాం గోపీఛాయానా పురా దక్షిణాభ్యః నేతోః కృష్ణవిషాణామితి కృష్ణవిషాణాం అవేతి చ్యుతేతే యతే పురా దక్షిణాభ్యః నేతోః కృష్ణవిషాణామితి కృష్ణవిషాణాం అవచ్యుతేదిత్యవచ్యుతేతే యోనిః ప్రజానామితి ప్రాజానాం పరా పాతుకేతి పరా పాతుకా స్యాత్ నీతాసో దక్షిణాసో చాత్వాలే కృష్ణవిషాణామితి కృష్ణవిషాణాం ప్రేతి అస్యతి యోనిః వై యజ్ఞస్య చాత్వాలం యోనిః కృష్ణవిషాణేతి కృష్ణ విషాణా యోనో ఏవ యోనిం దధాతి యజ్ఞస్య సయోనిత్వాయేతి సయోనిత్వాయ వాక్ వై దేవేభ్యః అపేతి అక్రామతే యజ్ఞాయ అతిష్ఠమానా సా వనస్పతి ప్రేతి అవిశతే సా ఏషా వాక్ వనస్పతిషు వదతి యా దుందుభౌ యా తూణవే యా వీణాయాం యతే దీక్షితదండమితి దీక్షితదండం ప్రయచ్చతి ప్రాయచ్చతి వాచం ఏవ అవేతి రంధే ఔదుంబరః భవతి ఓర్క్ వై ఉదుంబరః ఊర్జం ఏవ అవేతి రుంధే ముఖేన సంమిదైతి సంమిదః భవతి ముఖతః ఏవ అస్మై ఊర్జం దధాతి తస్మాత్ ముఖతః ఊర్జా భుంజతే క్రీతే సోమే మైత్రా వరుణాయేతి మైత్రా వరుణాయ దండం ప్రేతి యచ్చతి మైత్రా వరుణ ఇతి మైత్రా వరుణః హి పురస్తాత్ ఋత్విగ్భ్య ఇత్యుక్తే వాచం విభజतीति విభజతి తాం ఋత్విజः యజమానే ప్రదీతి స్థాపయంతి స్వాహా యజ్ఞం మనసా ఇతి ఆహ మనసా హి పురుషः యజ్ఞం అభిగచ్చतीत्यభిగచ్చతి స్వాహా ద్యావా పృథివీభ్యామితి ద్యావా పృథివీభ్యాం ఇతి ఆహ ద్యావా పృథివ్యారితి ద్యావా పృథివ్యోః హి యజ్ఞః స్వాహా గురు అంతరిక్షాత్ ఇతి ఆహ అంతరిక్షే హి యజ్ఞః స్వాహా యజ్ఞం వాతాదేయేతి ఇతి ఆహ అయం వావాయాః భవతే తం ఏవ సాక్షాదితి సాక్షాత్ ఏతి రభతే ముష్టీతి కరోతి వాచం యచ్చతి యజ్ఞస్య శిష్ట అయం బ్రాహ్మణః ఇతి ఆహ త్రిః ఉపాగస్విత్యుపాగంసో ఆహ త్రిః ఉచ్చైః ఉభయేభ్యః ఏవాయేనం
देवमनुष्येभ्य इति देव मनुष्येभ्यः प्रेति आहान पुरा नक्षत्रेभ्यः वाचं वीति यत् पुरा नक्षत्रेभ्यः वाचं विसृजेदिति विसृजेत् यज्ञं वीति छिञ्जात् उदितेष्विच्युत नक्षत्रेषु व्रतं कृणुत इति वाचं वीति सृजति यज्ञव्रत इति यज्ञं वै दीक्षितः यज्ञं एव अभीति वाचं वीति सृजति यदि विसृजेदिति विसृजेत् वैष्णवीं अन्विति ब्रूयात् यज्ञः वै विष्णुः यज्ञेन यज्ञं समिति तनोति दैवीं धियं मनामहे इति आह यज्ञम् एव तत् मनदयति सुपारेति सोपारानः असत् वसे इति आह उच्यम् एव अवेदि रुन्धे ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति होतव्यं दीक्षितस्य गृहा न होतव्या इति हविः वै दीक्षितः यत् जुहुयात् यजमानस्य अवधायेत्यवधाय जुहुयात् यत् न जुहुयात् यज्ञपरुरिति यज्ञपरोः अन्तः यात् ये देवाः मनोजाता इति मनः जाताः मनोयुज इति मनः इति आह प्राणा इति प्राणाः वै देवाः मनोजाता इति मनः जाताः मनोयुज इति मनः युजः तेषु एव परोक्षमिति परः अक्षं जुहोति तत् न इव हुतं न इव अहुतं स्वपन्तं वै दीक्षितं रक्षागुंसि जिघागुंसन्ति अग्निः खलु वै रक्षः अग्नेः त्वं स्विति जागृहि वयं स्विति बन्धिषीमहि इति आह अग्निम् एव अधिपामित्यधीपां कृत्वा स्वमिति रक्षसा अपहत्या इत्यपहत्यै अव्रत्याम् इव वै एषः करोति यः दीक्षितः स्वपिति त्वम् अग्ने व्रतपा इति व्रतपाः असि इति आह अग्निः वै देवानां व्रतपतिरिति व्रतपतिः सः एव येनं व्रतम् येति लम्भयति देवः येति मत्येषु येति इति आह देवः हि एषः सन् मत्येषु त्वां यज्ञेषु ईड्यः इति आह एतां हि यज्ञेषु ईडते अवेति वै दीक्षिता ते सुषुप्तः इन्द्रियां देवताः क्रामन्ति विश्वे देवाः अभीति माम् एति अववृत्रन् इति आह इन्द्रियेण एव येनम् देवताभिः समिति नयति यत् एतत् जुहोन ब्रूयात् यावतः एव पशून् अभीति तावन्तः अस्य बसवः जुहोरास्व यत् सोमा इति भूया भरा इति आह अपरिमितानित्यपरिमितानि एव अवेति रुन्धे चन्द्रम् असि मम भोगाय भव इति आह देवताम् एवायनाः परीति गृह्णाति वायवे त्वा वरुणाय त्वाहा इति अनुदिशेदित्यनोदिशेत् यथा देवतमित्ययथा देवतं दक्षिणाः गमयेत् येति देवताभ्यः वृश्चेत एवं एताः अनुदिशतीत्यनोदिशति कथा देवतमिति कथा देवतम् एव दक्षिणाः गमयति न देवताभ्यः येति वृश्चते देवीः आपः अपां न पात् इति आह यत् यज्ञं सदेवमिति स देवं तत् वः मा अवेति क्रमेशम् अच्छिन्नं दन्तं पृथिव्यामिति केशम् इति आह सेतुं एव कृत्वा अतिथि एति
देवाः वै देवयजनमिति देवायजनम् अध्यवसायेत्यधि अवसायादिशाना प्रेति अजानते अन्याम् उवेति अधावन्ने त्वया प्रेति जानामा ते अदित्यां समिति अत्रियन्ता त्वया प्रेति जानामा इति सा अब्रवीत् वरं वृणये मत्प्रायणा मते प्रागडाः एवावः यज्ञाः मदुदयना इति मद उदयनाः असन्ने इति तस्मात् प्रायणीय इति प्रायणीयाः आदित्याः उदयनीय इत्यत् अयनीयाः पञ्चदेवताः यजति पञ्चदिशाः इति प्राज्ञातिः अथो इति पञ्चाक्षरेति पञ्चाक्षराः वन्ति पाङ्गाः यज्ञाः यज्ञम् एवावेति रुन्धे बध्यां स्वस्तिम् अयजन्ने प्राचीमेव तया दिशंव्रेति अजानन्ने अग्निनाः सोमेन प्रीतिं सवित्रावदीतिमदित्या ऊर्ध्वां बध्यां स्वस्तिम् यजति प्राचीमेव तया दिशंव्रेति जानाति वत्सा स्वस्तिम् इष्ट्वा अग्नि सोमामित्यग्नि सोमो यजति चक्षुषी इति वै यदेति यदे अग्नि सोमामित्यग्नि सोमो ताभ्याम् एव अन्विति पश्यति रोचनो रोचमानः शोभनः शोभमानः कल्याणः కళ్యాణమునకు అందములాయను అదననివి అందములాయను అదననివి అందములాయను అదననివి అందములాయను అదననివి అందములాయను అదననివి సలవక చూచేటి చూపులివి కలువల శేషలు కలికి నీకును సలవక చూచేటి చూపులివి సొలవక చూచేటి చూపులివి చిలుకుల మొల్లల శేషలు మీలో చిలుకుల మొల్లల శేషలు మీలో నలుగడ ముసి ముసి నవ్వులివి నలుగడ ముసి ముసి నవ్వులివి నలుగడ ముసి ముసి నవ్వులివి కందువమి నిత్య కళ్యాణమునకు అందములాయను అదననివి అందములాయను అదననివి అందములాయను అదననివి అందములాయను అదననివి ఆ
अग्निशोमावित्यग्नि सोमौ इष्ट्वा सवितारं यजति सवितृप्रसूदगिति सवितृ प्रसूदः एव अन्विति पश्यति सवितारं इष्ट्वा अदितिं यजति यं वै अदितिः अस्याम् एव प्रतिष्ठायेति प्रतिष्ठाय अन्विति पश्यति अदितिम् इष्ट्वा मारुतिं ऋजम् अन्विति आह मरुतः वै देवानां विशः देवविषमिति देवाविषं खलु वै कल्पमानं मनुष्यविषमिति मनुष्यविषम् अन्विति कल्पते हेगरे मारुतिं ऋजम् अन्वाहेत्यनु आह विषां क्लृप्ते ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति प्रयाजवदिति प्रयाजवत् अननो याजमित्यननो याजम् प्रायणीयमिति प्रायणीयं कार्यम् अनुयाजवदित्यनो याजवत् अप्रयाजमित्यप्रायाजम् उदगनीयमित्युत अयनीयम् इति इमे वै प्रयाजा इति प्रायाजाः अमीति अनुयाजा इत्यनुयाजाः सा एव सा यज्ञस्य सन्ततिरिति सन्ततिः तत् तथा कार्यम् आत्मा वै प्रयाजा प्रयाजाः प्रजेति प्रजा अनुयाजा इत्यनुयाजाः सा एव सा यज्ञस्य सन्ततिरिति सन्ततिः तत् तथा कार्यम् आत्मा वै प्रयाजा इति प्रयाजा प्रजेति प्रजा अनुयाजा इत्यनुयाजाः यत् प्रयाजानिति प्रयाजान् अन्तर्यादित्यन्तः यात् आत्मानम् अन्तः यात् यत् अनुयाजानित्यनुयाजान् अन्तर्यादित्यन्तः यात् प्रजामिति प्रजाम् अन्तः यात् यतः खलु वै यज्ञस्य विततस्येति विततस्य न क्रियते तद् अन्विति यज्ञः परेति भवति यज्ञं परा भवन्तमिति परा भवन्तं यजमानः यो दीक्षां रेचयति सप्ताहं प्रचरन्ति सप्त वै शीर्षण्याः प्राणाः प्राणादीक्षा प्राणिरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। जयलक्ष्मी वरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा జల నిధిలోని
పసనైన మీగడా పాల జల నిధిలోని పసనైన మీగడా పాల జల నిధిలోని పసనైన మీగడా మేలిమి తామెరలోని మించువాసన పాల జల నిధిలో